अंतरिक्षे पयोधाः पयस्वतीः प्रदिशः सन्तु मयजम्मा भगवते रुरुभैरवाय नमो नमः। पयस्नानं समर्पयामि। पयस्नानान्ते शुद्धोदकजलस्नानं समर्पयामि। शुद्धां आचमनीयं जलं समर्पयामि। कल्पान्तहिनोत्तमा भैरवाय नमस्तुभ्यमरुभ्यां दातुमर्हते। श्री रुरुभैरवाय नमो नमः। कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं सदा वसन्तामृतयारविन्दे भवं भवानी सहितं नमामि। भगवते रुरुभैरवाय नमो नमः। उमादाधिकरावणो आकारिकांशणो रश्मस्यपाजिनः शूरभिनो मुखाकारत प्राण आयुगोंखितारिखता भगवते रुरुभैरवाय नमो नमः। दधिस्नानं समर्पयामि। दधिस्नानान्ते शुद्धोदकजलस्नानं समर्पयामि। शुद्धां आचमनीयं जलं समर्पयामि। भगवते रुरुभैरवाय नमो नमः। भगवते रुरुभैरवाय नमो नमः। भस्मोदकस्नानं समर्पयामि। भस्मोदकस्नानान्ते शुद्धोदकजलस्नानं समर्पयामि। शुद्धां आचमनीयं जलं समर्पयामि। सन्नुतः जहासदिशो मृडयादिनः नमोऽस्तुनि सहस्राक्षाय मीडुके अतौजेऽस्तु आनो हन्तेभ्यो करन्नमः प्रपञ्चधन् राज्ञो जम्मा जाचते हसैकवः पराता भगवो वपाद्यन्तनुः कपिलिनो विशल्योर्वाणमा उता अनेसन्नस्य जातिकव आवुरशनिघं